श्री लक्ष्मी नारायणाष्टकम्। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिम् आपदान्धवमच्युतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षण संयुतं अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिदचित सर्वजन्तूनां आधारं वरदं परम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिं अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिम् आपदान्धवमच्युतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षण संयुतं अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिदचित सर्वजन्तूनां आधारं वरदं परम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिं अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिम् आपदान्धवमच्युतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षण संयुतं अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिदचित सर्वजन्तूनां आधारं वरदं परम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिं अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिम् आपदान्धवमच्युतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षण संयुतं अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिदचित सर्वजन्तूनां आधारं वरदं परम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिं अशेष दुःख शान्त्यर्थं
लक्ष्मी नारायणं भजे। पीतांबरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिम् आपदान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। पीतांबरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिम् आपदान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। पीतांबरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिम् आपदान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षणसंयुतम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। पीतांबरधरं विष्णुं विलसत्सूत्रशोभितम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेषजगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिम् आपदान्धवमच्युतम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेषदुःखशान्त्यर्थं लक्ष्मी नारायणं भजे।
सुहृदयं सर्वभूतानां सर्वलक्षणसंयुतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिम् आपदान्धवमच्युतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षणसंयुतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिम् आपदान्धवमच्युतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षणसंयुतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति। आर्तानां दुःखशमने दीक्षितं प्रभुमव्ययम् अशेष जगदाधारं लक्ष्मी नारायणं भजे। अपार करुणाम्बोधिम् आपदान्धवमच्युतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। भक्तानां वत्सलं भक्ति गम्यं सर्वगुणाकरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। सुहृदयं सर्वभूतानां सर्वलक्षणसंयुतम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। चिदचित् सर्वजन्तूनाम् आधारं वरदं परम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। शङ्खचक्रधरं देवं लोकनाथं दयानिधिम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। पीताम्बरधरं विष्णुं विलसत्सूत्रशोभितम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। हस्तेन दक्षिणेनाजम् अभयप्रदमक्षरम् अशेष दुःख शान्त्यर्थं लक्ष्मी नारायणं भजे। यः पठेत् प्रातरुत्थाय लक्ष्मी नारायणाष्टकम् विमुक्तः सर्वपापेभ्यः विष्णुलोकं स गच्छति।
इति श्री लक्ष्मी नारायणाष्टकम् श्री नारायणार्पणमस्तु। ओम श्री नारायणाय नमः।